ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಇವತ್ತು ವೃದ್ಧಿಯೋಗದ ಫಾಲ್ಗುಣ ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿ. ಹಾಗಾಗಿ ಇವತ್ತು ನಾವು ಶ್ರೀ ಗಣಾಧೀಶ ದೇವರ ಒಂದು ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ 3 ಹೊತ್ತು ಆದಷ್ಟು ಹೆಚ್ಚು ಬಾರಿ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಸಂಕಷ್ಟಗಳು ದೂರವಾಗುತ್ತವೆ, ಅಭಿವೃದ್ಧಿ ದೊರೆಯುತ್ತದೆ, ಸಕಲ ಇಷ್ಟ ಸಿದ್ಧಿಯಾಗುತ್ತದೆ, ಧನಸಿದ್ಧಿಯಾಗುತ್ತದೆ, ದುಷ್ಟಶಕ್ತಿಗಳು ನಾಶವಾಗುತ್ತವೆ ಮತ್ತು ವಿದ್ಯೆ ಬುದ್ಧಿ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಈ ಮಂತ್ರವನ್ನು ಇಂದು ನೀವೇ ಪಾರಾಯಣ ಮಾಡಿದರೆ ಉತ್ತಮ. ಕಾರಣಾಂತರಗಳಿಂದ ಮಂತ್ರ ಪಾರಾಯಣ ಮಾಡಲು ಸಾಧ್ಯವಾಗದಿದ್ದರೆ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಶ್ರವಣ ಮಾಡಿ ಬಂಧುಗಳೇ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ನಿಮಗೆ ಗಂಟು ನೋವು ಇದ್ದರೆ ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ. ಆಡು ಸೋಗೆಯ ಗಿಡದ ಎಲೆಯನ್ನು ತೆಗೆದುಕೊಂಡು ಅವುಗಳನ್ನು ಚೆನ್ನಾಗಿ ತೊಳೆದುಕೊಳ್ಳಿ. ನಂತರ ಎಲೆಗಳನ್ನು ಜಜ್ಜಿ 2 ಲೋಟ ನೀರಿಗೆ ಹಾಕಿ ಚೆನ್ನಾಗಿ ಬಿಸಿ ಮಾಡಿ. ಬಿಸಿ ಮಾಡುತ್ತಾ ನೀರನ್ನು 1 ಲೋಟಕ್ಕೆ ಇಳಿಸಿ. ಆಮೇಲೆ ಈ ಕಷಾಯದ ಅರ್ಧ ಲೋಟವನ್ನು ಬೆಳಿಗ್ಗೆ ಮತ್ತು ಇನ್ನುಳಿದ ಅರ್ಧ ಲೋಟವನ್ನು ಸಂಜೆ ಸೇವಿಸಿ. ಈ ರೀತಿ 15 ದಿನಗಳ ಕಾಲ ಈ ಕಷಾಯವನ್ನು ಸೇವಿಸಬೇಕು. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ಶ್ರೀ ಗಣೇಶಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ. ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ಸ್ವಾನಂದವಾಸಿನೇ ತುಭ್ಯಂ ಸಿದ್ಧಿಬುದ್ಧಿವರಾಯ ಚ ವರದಾಭಯಹಸ್ತಾಯ ನಮಃ ಪರಶುಧಾರಿಣೇ. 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 स्वानन्दवासिने तुभ्यं सिद्धिबुद्धिवराय च वरदाभयहस्ताय नमः परशुधारिणे। स्वानन्दवासिने तुभ्यं सिद्धिबुद्धिवराय च। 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 वरदाभयहस्ताय नमः परशुधारिणे।